नेयं महावीरं ब्रह्मविष्णुशिवात्मकं तरुणार्कप्रभं शान्तं रामदूतं नमाम्यहं। श्रीहनुमान् जय जय हनुमान्। यत्र एतदवदृश्यते सहस्रतत्र नीयते एकगं हि शिरो नानामुखे कृत्स्नं तदृतलक्षणम् उभयतः सप्तेन्द्रियाणि जल्पितन्द्रे वदत्यते शुक्लकृष्णे संवत्सरस्य दक्षिणवामयोः पार्श्वयोः तस्यैषा भवति ध्येयस्सदा सवितृमण्डलमध्यवर्ती नारायणसरसयासनसन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटहार हिरण्मयो प्रोद्धृतशङ्खचक्रः शङ्खचक्रगदापाणे द्वारकान्लयाचित गोविन्दपुण्डरीकाक्षरक्षमां शरणागतस्तुभ्यं प्रसीद मम भास्कर दिवाकरणमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्तास्वरतमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। लोहितम्रतमारूढं सर्वलोकपितामहं महापापहरं वन्दे तं सूर्यं प्रणमाम्यहं। त्रैगुण्यं च महावीरं ब्रह्मविष्णुमहेश्वरं